ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ದಂಡಿ ಪಂಡಿತರು ಶಿವದೇವರ ಅನಾಮಯ ಸ್ತೋತ್ರವನ್ನು ರಚಿಸಿದ್ದಾರೆ. ಈ ಸ್ತೋತ್ರದಿಂದ ನಾವು ಇವತ್ತು 2 ಸಾಲಿನ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿನಿತ್ಯ ಜಪಿಸಿದ್ರೆ ಅಥವಾ ಕೇಳಿದ್ರೆ ಭಕ್ತರಿಗೆ ಕಾಮಿತ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗ್ತವೆ, ಆರೋಗ್ಯ ಸಂರಕ್ಷಣೆಯಾಗುತ್ತದೆ, ರೋಗಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ ಮತ್ತು ಮನಸ್ಸಿನ ಕಿರಿಕಿರಿ ದೂರವಾಗ್ತದೆ. ಈ ಮಂತ್ರದ ಹೆಸರು ಅನಾಮಯ ಮಂತ್ರ. ಅನಾಮಯ ಅನ್ನುವ ಶಬ್ದದಲ್ಲಿ 2 ಪದಗಳಿವೆ, ಅನ್ ಮತ್ತು ಆಮಯ. ಅನ್ ಅಂದ್ರೆ ಇಲ್ಲದೇ ಇರುವುದು ಮತ್ತು ಆಮಯ ಅಂದ್ರೆ ರೋಗಗಳು. ರೋಗಗಳು ಇಲ್ಲದೇ ಇರುವ ಪರಿಸ್ಥಿತಿಯೇ ಅನಾಮಯ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಕಪಿಲ ಅನ್ನುವುದು ಯಾವ ಬಣ್ಣ ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಡಿ, ಕಂದು ಬಣ್ಣ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಅನುಪ್ರಕಾಶ ಮಸ್ಕಿ. ಅನುಪ್ರಕಾಶ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಶಿವದೇವರ ಯಾವ ರೂಪ ಚಿನ್ನವನ್ನು ಆಕರ್ಷಿಸುತ್ತದೆ? ಎ, ನೀಲಕಂಠ ರೂಪ, ಬಿ, ಸ್ವರ್ಣಾಕರ್ಷಣ ಭೈರವ ರೂಪ, ಸಿ, ಭೈರವ ರೂಪ, ಡಿ, ರುದ್ರ ರೂಪ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಅನಾಮಯ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಅನಾಮಯಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಸ್ತವನ ಮನನ ಕಾಮೇನಾತ್ಮನೋ ಅನಾಮಯಾಖ್ಯ ಭವತಿ ವಿಗತ ರೋಗೋ ಜಂತುರೇತಜ್ಜಪೇನ. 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 ಸ್ತವನ ಮನನ ಕಾಮೇನಾತ್ಮನೋ ಅನಾಮಯಾಖ್ಯ. भवति विगतरोगो जन्तुरेतज्जपेन। स्तवनमननकामेनात्मनो अनामयाख्या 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 भवति विगतरोगो जन्तुरेतज्जपेन।